नमो नमः। ईपीजी पाठशालायां भवतः स्वागतम्। अहं डॉक्टर प्रवेश व्यासः राष्ट्रीयसंस्कृतसंस्थाने जयपुरपरिसरे ज्योतिषविभागे सहायकाचार्योऽस्मि। अद्य वयं ज्योतिषशास्त्रस्य ताजिक विषये पठामः। त्रिस्कन्धात्मके ज्योतिषशास्त्रे होरास्कन्धः व्यक्तिविशेषस्य फलकथनं करोति, अथवा वक्तुं शक्यते यत् व्यष्टिफलकथनमेव होराशास्त्रस्य प्रमुखविषयः। ताजिकशास्त्रमपि वर्षकुण्डल्याः माध्यमेन तात्कालिकप्रश्नलग्नकुण्डल्याः माध्यमेन च व्यक्तिविशेषस्य फलं प्रकटयति। अतः ताजिकशास्त्रस्यापि होरास्कन्धे एव अन्तर्भावः आचार्यैः कृतः। यवनविद्वद्भिः भारतीय आचार्यैः अपि च विविधग्रन्थाः स्वस्वभाषायां लिखिताः। तद्वशादेव ताजिकशास्त्रस्य व्युत्पत्तिः जाता। शास्त्रमेतत् भारतीयविद्वद्भिः भूरिशः प्रशंसितः। इदानीमपि अस्य शास्त्रस्य बहुप्रचारः प्रयोगश्च वर्तते। संस्कृतविश्वविद्यालयेषु फलितज्योतिषपाठ्यक्रमान्तर्गतः ताजिकशास्त्रस्य सुप्रसिद्धः ग्रन्थः ताजिकनीलकण्ठी निर्धारितः वर्तते। अस्मिन् पाठे भवान् ताजिकशास्त्रस्य विस्तृतपरिचयं प्राप्स्यति। ताजिकशास्त्रस्य ग्रन्थानां, ग्रन्थकाराणां, प्रमुखविषयाणां सन्दर्भे, इतिहाससन्दर्भे, ताजिकशास्त्रस्य वैशिष्ट्यसन्दर्भे च पाठे अस्मिन् संक्षेपेण वर्णनं कृतमस्ति। अतः सावधानेन शृणोतु भवान्। आदौ ताजिकशास्त्रस्य परिचयः। ताजिकशास्त्रं मुख्यतया जातकस्य वर्षकुण्डल्याधारेण वर्षफलकथनं वर्णयति। एषा पद्धतिः यवनैः मुख्यतया सम्प्राप्ता इति ताजिकशास्त्राणाम् अवलोकनेन ज्ञायते। यवनानां प्रभावस्तु वराहमिहिरकालादपि बहुपूर्वमासीत्। यवनज्योतिषाचार्याः भारते ऋषिवत् आदरं सम्प्राप्ताः तस्मिन् काले आसन्। यथा आचार्यवराहमिहिरेण 5म्यां शताब्द्यां बृहत्संहिताग्रन्थे विहितं। म्लेच्छा हि यवनास्तेषु सम्यक् शास्त्रमिदं स्थितं, ऋषिवत्तेऽपि पूज्यन्ते किं पुनर्देवविद्विजाः। बृहज्जातकग्रन्थेऽपि आचार्यवराहमिहिरेण विविधयवनभाषायाः शब्दाः निर्दिष्टाः, यथा पणफर, हिबुक, मेषूरण, आपोक्लिम, क्रिय, ताबुरी, जितुम, कुलिर, लेय, पातोन, जूक, कौर्प्य, तौक्षिक, आकोकेरो, हृद्रोगस्, इत्थम् इत्यादयः राशीणां नामानि अपि विहितानि। अतः भारतीयज्योतिषे यवनानां प्रभावस्तु स्पष्ट एव प्राचीनकालात्। परन्तु अनेन एवं न वक्तुं शक्यते यत् सम्पूर्णज्योतिषशास्त्रस्य आविष्कारः यवनैः एव कृतम् आसीत्, यवनादेव भारते समागतः। यतोहि यवनानाम् आगमनात् पूर्वमपि गर्ग, भृगु, पराशरादि आचार्याणां ग्रन्थाः उपलब्धाः आसन्। यथा हि ढुण्डिराजपुत्रेण गणेशेन स्वकीयजातकभूषणपद्धतिग्रन्थे विहितं गर्गाध्येर्यवनैश्च रौमखमुखैः सत्यादिभिः कीर्तितं शास्त्रं ताजिकसंज्ञकम्, अर्थात् गर्गादि रोमकमुखैः सत्याचार्यादिभिः च अस्मिन् ताजिकशास्त्रे ग्रन्थाः विलिखिताः आसन्। तत्र वर्षकुण्डल्याः निर्माणं कदा भवति इति जिज्ञासायाम् उच्यते। यस्मिन् समये गोचरवशात् तात्कालिकसूर्यः जन्मकालिकसूर्यतुल्यः भवति, तदा जातकस्य जन्मकालात् सौरवर्षस्य आरम्भः भवति। तस्य कालस्य यस्मिन् काले जन्मकालिकसूर्येण तुल्यः गोचरवशात् सूर्यः भवति, तस्य कालस्य लग्नकुण्डली एव वर्षकुण्डली संज्ञया अभिधीयते। वर्षकुण्डल्याधारेण जनस्य एकवर्षस्य शुभाशुभफलानां विवेचनं सूक्ष्मतया कर्तुं शक्यते। एषा एव पद्धतिः ताजिकशब्देन ज्ञायते। ताजिकशास्त्रे वर्षप्रवेशकालीनलग्नमाश्रित्य फलादेशः क्रियते। यथोक्तं हायनरत्नसंज्ञग्रन्थे दामोदरसुतेन बलभद्रेण यवनाचार्येण पारशिकभाषया प्रणीतं ज्योतिषशास्त्रैकदेशरूपं वार्षिकादि नानाविधफलादेशफलकशास्त्रं ताजिकशब्दवाच्यं
तदन्तरभूतैः समरसिंहादिभिः ब्राह्मणैः तदेव शास्त्रं संस्कृतशब्दोपनिबद्धं ताजिकशब्दवाच्यम् अत एव तैः ता एव इक्कवालादयः यावन्यः संज्ञा उपनिबद्धाः इति बलभद्रेण स्वकीये ग्रन्थे विहितम्। वस्तुतः फलितज्योतिषम् अपि दशा अन्तर्दशा माध्यमेन प्रत्येकस्य वर्षस्य फलं प्रकटयति। तथापि ताजिकशास्त्रमाध्यमेन वर्षस्य फलम् अत्यन्तसूक्ष्मतया प्रतिपादयितुं शक्यते। अत एव अस्य तावत् प्रचारश्च जातः भारते। यथा जातकशास्त्रे विंशोत्तरयादि दशा अन्तर्दशा द्वारा फलानि भवन्ति, तथैव एकवर्षस्य फलकथनार्थं ताजिकशास्त्रे पात्यायनी दशा अन्तर्दशा भवति। अस्यामपि दशायाम् अन्यग्रहाणाम् अन्तर्दशाः भवन्ति। सामान्यतः ताजिकशास्त्रे संज्ञातन्त्रं, वर्षतन्त्रं, प्रश्नतन्त्रं चेति त्रयः विभागाः निरूपिताः दृश्यन्ते। वस्तुतः वार्षिकतन्त्रमेव अस्य प्रधानविषयः, यतो हि वर्षतन्त्रे एव वर्षस्य सम्पूर्णफलादेशः विहितः वर्तते। संज्ञाप्रश्नतन्त्रे तु पूरके एव। यतो हि ताजिकशास्त्रे वर्णितेषु दशवर्गेष्वपि भिन्नता दृश्यते जातकशास्त्रात्। विशेषतः त्रिंशांश विभागाः तु सर्वथा भिन्नाः एव सन्ति। तथा च ताजिकशास्त्रे दृक्काणस्यापि एका नूतना प्रक्रिया प्राप्यते। ताजिकशास्त्रे विविधग्रन्थाः रचिताः सन्ति। तेषु देवज्ञनीलकण्ठरचितः ताजिकनीलकण्ठीग्रन्थः एव सर्वाधिकप्रसिद्धः। जातकग्रन्थेषु नवग्रहाणां फलानि वर्णितानि सन्ति, परन्तु ताजिकग्रन्थेषु मुन्तहासंज्ञकः एकः नूतनग्रहः अपि प्रतिपादितः वर्तते। तस्य ग्रहवशादपि फलानि विहितानि सन्ति। ताजिकशास्त्रे मुख्यतया फलकथनार्थं षोडशयोगाः विहिताः सन्ति। तेषु षोडशयोगेषु इत्तसालयोगस्य महत्त्वं प्रश्नशास्त्रेऽपि विशेषेण भवति। ग्रहस्पष्टवशात् लग्नस्पष्टवशात् च 50 सहमानां साधनं क्रियते। तेषां सहमानां फलवशादपि वर्षस्य फलं ज्ञायते। ताजिकशास्त्रे ग्रहाणां दृष्टयः अपि भिन्नाः सन्ति। काश्चन दृष्टयः वैरिकराः भवन्ति, काश्चन दृष्टयः मैत्रिकराः भवन्ति। ताजिकशास्त्रे वर्षेश्वरस्य सर्वाधिकतया महत्त्वं विहितम्। अतः वर्षेश्वरनिर्धारणं ताजिकग्रन्थेषु सूक्ष्मतया विहितमस्ति। वर्षतन्त्रे सर्वप्रथमं वर्षे अरिष्टयोगाः, अरिष्टभङ्गयोगाः, 12 भावानां फलानि, मुन्तहाफलविचार, वर्षेश्वरस्य फलविचारः, ग्रहाणां पात्यायनी दशा अन्तर्दशानां फलविचारः, मासेशस्य फलं, दिनेशस्य फलं, तथा च एकवर्षस्य फलप्रतिपादनार्थं विविधविषयाः निरूपिताः सन्ति। एतैः विषयैः एव ताजिकशास्त्रेण सूक्ष्मतया एकस्य वर्षस्य फलविचारः कर्तुं शक्यते। अतः दैवज्ञनीलकण्ठेन ताजिकनीलकण्ठीग्रन्थे ग्रन्थरचनायाः प्रयोजनं वर्षतन्त्रारम्भे विहितं यत् जातकशास्त्रोक्तशुभाशुभफलं वर्षाधिकेन स्थूलकालेन फलं ददाति। यतो हि तत्र गणितेन वर्षसमूहात्मकाः दशाः प्राप्यन्ते। तस्मिन् फले दैवज्ञानां बुद्धिः न स्फुरति। अर्थात् कस्मिन् समये किं फलं भवति इति ग्रहाणां दशा अन्तर्दशा माध्यमेन अत्यधिकसूक्ष्मतया वक्तुं न शक्यते। अतः तादृशे सूक्ष्मफलविचारे देवज्ञानां बुद्धिः स्फुटा न भवति। अतः वर्षमध्ये सूक्ष्मफलज्ञानार्थम् अहं दैवज्ञनीलकण्ठ ताजिकशास्त्रात् वर्षफलं वदामि इति उक्तम्। यथोक्तं जातकोदितदशाफलं च यत् स्थूलकालफलदं स्फुटं नृणां तत्र न स्फुरति दैवविन्मतिस्तद्ब्रुवेऽब्धफलादिताजिकात् इति वर्षफले तेन श्लोके निगदितम्। एवमस्ति ताजिकशास्त्रस्य संक्षिप्तपरिचयः। इदानीं वयं ताजिकशास्त्रस्य प्रमुखग्रन्थानां ग्रन्थकाराणां च विषये पठामः। गणेशाचार्यः ताजिकभूषणग्रन्थे गर्गप्रभृतिमुनीन् सत्याचार्यप्रभृतीन् आचार्यान् च ताजिकशास्त्रकर्तृकत्वेन स्मरति। मध्यकाले यत्र भारतीय आचार्याणां दृष्टिः सिद्धान्तप्रणयने प्रवृत्ताः आसीत्, तदानीं यवनेषु ताजिकविषयं समनोयोगेन विकसितम् आसीत्। गर्गादिमुनिप्रणीतं ताजिकशास्त्रं सत्याचार्यप्रोक्तताजिकग्रन्थाश्च यद्यपि सम्प्रति न उपलभ्यन्ते, तथापि
ततो गृहीतानि उद्धरणानि तु यत्र तत्र प्राप्यन्ते एव। सत्याचार्य अनन्तरं ये हि ताजिकग्रन्थाः अस्माभिः श्रुताः दृष्टाश्च तेषां संक्षिप्तपरिचयः अत्र उपस्थाप्यते। प्रथमः अस्ति ग्रन्थः ताजिक् तन्त्रसारः। ताजिक् तन्त्रसारग्रन्थः समरसिंहः प्रणीतः वर्तते। अस्य 55 शकाब्दकाले रचना जाता। तात्कालीन लिखिता प्रतिलिपिः इदानीमपि लभ्यते। अतः ग्रन्थकारस्य ग्रन्थरचनायाश्च कालः ततः पूर्वमेव सिद्ध्यति। अयं ग्रन्थः हायनरत्नकारेण स्वकीये ग्रन्थे स्मृतः। अतः अस्य रचनाकालः 50–1200 शकाब्दम् अभितः मन्यते। द्वितीयः दैवज्ञालङ्कृति ग्रन्थः। अयं ग्रन्थः तेजसिंहाख्येन दैवज्ञेन 13–शकाब्दकाले प्रणीतः इति भण्डारकरसाक्ष्येन ज्ञायते। अस्मिन् ग्रन्थेऽपि ते एव विषयाः निरूपिताः सन्ति ये खलु सर्वेष्वपि ताजिकग्रन्थेषु प्राप्यन्ते। तथापि अत्र विशेषेण वार्षिकतन्त्रं विस्तरेण विवेचितं वर्तते। अपरः ग्रन्थः वर्तते केशवीयताजिकपद्धतिः। अयं ग्रन्थः नन्दिग्रामनिवासिना विदुषा केशवदैवज्ञेन प्रणीतः। ग्रन्थस्य रचनाकालः 15–1400 प्रणीतः इति मन्यते। अस्य ग्रन्थस्य मल्लारिणा विश्वनाथेन च टीकाः कृताः। केशवः कौशिकगोत्रीयः ब्राह्मणः आसीत्। तस्य पिता कमलाकराख्यः पण्डितः। केशवेन बहवो ग्रन्थाः रचिताः, यथा ग्रहकौतुकं, वर्षग्रहसिद्धिः, तिथिसिद्धिः, ग्रहचालनं, गणितदीपिका, जातकपद्धतिः, ताजिकपद्धतिः, आचारपद्धतिः, कुण्डाष्टलक्षणादि इत्यादयः। असौ न केवलं ग्रन्थप्रणेता अपि तु वेदकुशलश्च आसीत्। तेषु ग्रन्थेषु जातकपद्धतिः ताजिकपद्धतिश्च प्रसिद्धौ सर्वत्र लब्धप्रचारौ ग्रन्थौ स्तः। अपरः ग्रन्थः वर्तते ताजकसारः। अयं ग्रन्थः 45–1400 प्रणीतः। अस्य ग्रन्थस्य कर्ता दैवज्ञ हरिभट्टः आसीत्। अस्मिन् ग्रन्थे मुख्यरूपेण वर्षतन्त्रस्यैव निरूपणं कृतमस्ति। अपरः ग्रन्थः ताजिकभूषणपद्धतिः। अयं ग्रन्थः जातकाभरणस्य कर्तुः ढुण्डिराजपुत्रेण गणेशेन प्रणीतः। अस्मिन् ग्रन्थे सर्वाण्यपि ताजिकसम्बद्धतन्त्राणि विवेचितानि सन्ति। सिंहलताजिकम्। सिंहलताजिकस्य अस्तित्वं तु ग्रन्थान्तरादपि सिद्ध्यति। अस्मिन् ग्रन्थे ये 16 योगाः विहिताः ते तु ताजिकनीलकण्ठी ग्रन्थे वर्णितयोगेभ्यः नितान्तं भिन्नाः विलक्षणा एव सन्ति। यथा सिंहलताजिकग्रन्थे योगानां नामानि विहितानि गुलाला गुलाली खुशाला खुशाली फलासा फलूसी वदारा वदारी तमाला तमाली तगीते गतेगा नमेसव संजीर संजीव योगाः इत्येवं प्रकारेण यवननामानि विहितानि। एते योगाः न केवलं नामतो भिन्नाः अपि तु स्वरूपतोऽपि भिन्नाः सन्ति। सिंहलशब्दो देशवाचको व्यक्तिवाचको वा इति अधुनापि न निर्णीतः। आचार्यलोकमणिदाहालमते तु सिंहलाख्यः कश्चित् आचार्य एव आसीत्, परन्तु अत्र किञ्चित् प्रबलप्रमाणं न प्राप्यते। न च अस्य ग्रन्थस्य प्रणयनकालः एव ज्ञातः। ताजिकशास्त्रस्य प्रमुखविषयाणां वर्णनसन्दर्भे ताजिकनीलकण्ठी प्रोक्तानाम् इक्कवालादि 16 योगानां वर्णनं भविष्यति अग्रे। प्रसङ्गेऽस्मिन् उच्यते यत् यवनोक्ताः योगाः अपि इक्कवालादियोगैः भिन्नाः आसन्। तेषां च नामानि एवं सन्ति: मुकाविल्लकाविल्लालीललत्ता रिहन्दोषनागोषना चीनकोशाः कलावारवारा समाशल्यदिल्ला तथा बादला सन्दला चेति योगाः इत्येवं प्रकारेण यवननामानि योगानां प्राप्यन्ते। ततः परं ताजिकशास्त्रस्य सर्वाधिकमहत्वपूर्णः ग्रन्थः आयाति ताजिकनीलकण्ठी। ताजिकशास्त्रस्य अयं सर्वश्रेष्ठग्रन्थः वर्तते। अस्य ग्रन्थस्य रचना आचार्यनीलकण्ठेन 9–15 शकाब्दकाले कृता। अनन्तदेवज्ञस्य पद्मा नाम्नी भार्यायाः गर्भात् आचार्य श्रीनीलकण्ठस्य जन्म अभवत्। अनन्तदेवज्ञस्य 2 ग्रन्थौ प्रसिद्धौ। प्रथमः जातकपद्धतिः, द्वितीयः कामधेनु गणितटीका। नीलकण्ठदेवज्ञस्य पितामहस्य नाम चिन्तामणिः आसीत्। सः विदर्भदेशान्तर्गत धर्मपुरग्रामनिवासी आसीत्। मुहूर्तचिन्तामणिग्रन्थस्य रचयिता आचार्य श्रीरामः श्रीनीलकण्ठस्य अग्रजः। आचार्यनीलकण्ठेन 30 वर्षस्य अवस्थायां ताजिकनीलकण्ठी ग्रन्थस्य रचना कृता। अनेन नीलकण्ठस्य जन्मकालः 19–14 शकाब्दम् अभितः ज्ञायते।
अस्मिन् ग्रन्थे आचार्येण स्वकीयं ग्रहगणितगोलविषयकं पाण्डित्यम् अपि दर्शितमस्ति। तेन अस्य गोलकविषयज्ञानमपि सिद्ध्यति। अरबी पारसिकशब्दैः निर्मितैः अस्मिन् ताजिकग्रन्थे त्रीणि तन्त्राणि सन्ति। प्रथमं संज्ञातन्त्रं, द्वितीयं वर्षतन्त्रं, तृतीयं प्रश्नतन्त्रम्। ताजिकनीलकण्ठीग्रन्थे नीलकण्ठः समरसिंहस्य ताजिकतन्त्रसारस्य वचनानि शतशः अनुवदति। नीलकण्ठेन हायनसुन्दरग्रन्थोऽपि स्मृतः, परन्तु तद्विषये किमपि ज्ञानम् इदानीं न प्राप्यते। फलितज्योतिषद्वारा आजीविकाप्राप्तिहेतुः उपजीव्यरूपः नीलकण्ठीग्रन्थः सम्प्रति प्रत्येकं भारतीयज्योतिर्विदः गृहे समुपलभ्यते। सत्स्वपि अन्येषु ग्रन्थेषु ताजिकविषये ताजिकनीलकण्ठी एव सर्वाधिकप्रामाणिकग्रन्थः मतः। अस्य ग्रन्थस्योपरि नीलकण्ठपुत्रस्य गोविन्दस्य रसालाख्या, तत्पुत्रस्य माधवस्य, विश्वनाथस्य च टीकाः सन्ति। सम्प्रति केदारदत्तजोशी विरचिता हरिनेत्रवल्लभा हिंदी टीका अस्य ग्रन्थस्य अवगमनार्थे सुगमा सरला च व्याख्या वर्तते। ग्रन्थस्य भूमिकायां तेन लिखितं यत् राजा अकबरस्य सभायां पण्डितरूपेण नीलकण्ठाचार्याः विभूषिताः आसन्। ग्रन्थे ये विषयाः वर्णिताः सन्ति तेषां संक्षेपेण विवेचनम् अस्माभिः अग्रे पठिष्यति। हायनरत्नं 14+5 ताजिकनीलकण्ठ्याधारेण दामोदरपुत्रेण कान्यकुब्जवासिना बलभद्रमिश्रेण हायनरत्नग्रन्थः प्रणीतः। यथोक्तं ग्रन्थस्य आरम्भे गणाधीपं रामगुरोपदाब्जं दामोदराख्यं पितरञ्च नत्वा प्राचीनपद्यैर्बलभद्रनामा करोति श्रद्धायनरत्नसंज्ञं। बलभद्रेण पानिशाहसुजा राज्ञः काले राजमहलनामकस्थाने अस्य ग्रन्थस्य रचना कृता इति केदारदत्तजोशिना ताजिकनीलकण्ठीग्रन्थस्य भूमिकायां विहितं। यतो हि तदानीं यवनभाषायाः विषये ग्रन्थानां च विषये एतादृशी भावना आसीत् यत् न पठेद् यावनी भाषा न गच्छेद् जैनमन्दिरम्। परन्तु एतादृश उद्घोषः तात्कालिककट्टरपन्थी विद्वद्भिः उद्घोषितः आसीत्। परन्तु ताजिकशास्त्रस्य महत्त्वं दृष्ट्वा बलभद्रेण स्वग्रन्थे नूतन उद्घोषः प्रदत्तः। यवनभाषोक्तं ज्योतिषं पठनीयं, पठनेन दोषाः। ताजिककौस्तुभग्रन्थः। अयं ग्रन्थः बालकृष्णाख्येन विदुषा प्रणीतः। अस्य निवासस्थानं ताप्तिनद्या उत्तरतटस्थे प्रकाशसंज्ञकस्थाने आसीत्। अयं याज्ञवल्क्यगोत्रीयब्राह्मणः आसीत्। अपरः ग्रन्थः वर्तते ताजिकसुधानिधिः। अयं ग्रन्थः नारायणाख्येन विदुषा 6+16 प्रणीतः। असौ स्वप्रकृतिग्रन्थान्तरापेक्षया सुविस्तृतो ग्रन्थः वर्तते। बहुषु ताजिकग्रन्थेषु ताजिकशब्दस्य स्थाने तार्तीयक इति शब्दः प्राप्यते। तार्तीयकपदं ताजिकपदस्य संस्कृतरूपमेव सम्भवति। यद्वा होराशास्त्रस्य जातकप्रश्नताजिकाख्यभेदेषु तृतीयत्वेनापि यथोक्तं स्यात् इति आचार्यलोकमणिदाहालस्य मतमस्ति। एतदतिरिक्तमपि ज्ञानराजपुत्रस्य सूर्यस्य ताजिकालङ्कारग्रन्थः श्रूयते, यस्य कालः 63+14 मन्यते। ताजिकशास्त्रस्य एतावतां ग्रन्थानां विषये एव इदानीं पर्यन्तं ज्ञानमस्ति। अतः वक्तुं शक्यते यत् ताजिकशास्त्रे स्वतन्त्ररूपेण अधिकग्रन्थानां रचना तु न जाता, यथा जातकग्रन्थेषु सन्ति। यावन्तः ग्रन्थाः इदानीं लभ्यन्ते तेष्वेव समेषां विषयाणां समाहारः दृश्यते। पूर्वोक्ताः सर्वे ताजिकग्रन्थाः अपि सम्प्रति न उपलभ्यन्ते, यतो हि ताजिकनीलकण्ठीग्रन्थः एव सर्वाधिकप्रसिद्धः वर्तते। अत एव अस्य ग्रन्थस्य एव सर्वत्र उपलब्धता दृश्यते। इदानीं वयं ताजिकशास्त्रे वर्णितानां प्रमुखविषयाणां विषये पठामः। यतो हि पूर्वमुक्तं ताजिकनीलकण्ठी ताजिकशास्त्रस्य सर्वप्रसिद्धः सर्वश्रेष्ठग्रन्थश्च वर्तते। तन्मध्ये ताजिकशास्त्रस्य सर्वे विषयाः विस्तरेण वर्णिताः सन्ति। ताजिकशास्त्रेषु मुख्यतया 3 विभागाः प्राप्यन्ते। प्रथमं संज्ञातन्त्रं, द्वितीयं वर्षतन्त्रं, तृतीयं प्रश्नतन्त्रम्। आदौ संज्ञातन्त्रविषये पठामः। प्रथमं संज्ञातन्त्रे मेषादिराशीणां स्वरूपं विहितम्। यथा सर्वेष्वपि जातकग्रन्थेषु राशीणां स्वरूपं विहितमस्ति तथैव अस्मिन् ताजिकग्रन्थेऽपि, परन्तु तत्र राशीणां तत्त्वानुसारेण मित्रामित्रविभागः अपि विहितः। मेषसिंहधनुराशयः अग्नितत्त्वात्मिकाः भवन्ति, वृषकन्यामकरराशयः पृथ्वीतत्त्वप्रधानाः भवन्ति, मिथुनतुलाकुम्भराशयः वायुतत्त्वप्रधानाः भवन्ति, कर्कवृश्चिकमीनराशयः जलतत्त्वप्रधानाः भवन्ति। तेषु राशिषु
पृथ्वी-जल-तत्त्वराश्योर्मध्ये तथा अग्नि-वायु-तत्त्वराश्योर्मध्ये मित्रता भवति। एतद्भिन्नं पृथ्वी-वायु-तत्त्वयोर्मध्ये अग्नि-जल-तत्त्वयोर्मध्ये च शत्रुता भवति। अनेन विधिना गुरुशिष्ययोर्मध्ये, स्वामी-सेवकयोर्मध्ये, स्त्री-पुरुषयोर्मध्ये, मित्रयोर्मध्येश्च परस्परसम्बन्धस्य विचारः क्रियते। यथोक्तं ग्रन्थे धराम्बुनो अग्निसमीरयोश्च वर्गेषु ऋत्वं परतोऽरिभावः। तदनन्तरं वर्षप्रवेशस्य कालसाधनं, वर्षकुण्डल्याः निर्माणस्य विधिः च निर्दिष्टः। यदा गोचरवशात् सूर्यः जन्मकालिकसूर्येण तुल्यः भवति तदा जातकस्य नूतनवर्षप्रवेशः उच्यते। सः कालः कस्मिन् वासरे कस्यां तिथौ भविष्यति इति गणितेन साधयितुं शक्यते। अतः आदौ वर्षप्रवेशस्य तिथिसाधनं, वारसाधनं, लग्नसाधनं च विहितं। तस्य प्रवेशकालस्य लग्नकुण्डलीनिर्माणार्थं लग्नस्पष्टस्य विधिः, दशमलग्नसाधनस्य विधिः, ससन्धिद्वादशभावानां साधनं, चालनसाधनं, ग्रहस्पष्टसाधनं, चन्द्रस्पष्टसाधनं, चन्द्रसाधनार्थे भयार्थभोगसाधनं, दशमलग्न आनयनार्थं नतकालसाधनं, लग्नसाधनार्थं पलभा, स्वोदयमान, चरखण्ड, अयनांश इत्यादि विषयाः निरूपिताः सन्ति। तदनन्तरं विंशोपकबलसाधनं विहितं। यदा ग्रहभावतुल्यः भवति तदा तस्य पूर्णफलं भवति। यदि च ग्रहसन्धितुल्यं भवति तदा तु तस्य शून्यफलं भवति। तदनन्तरं दशवर्गाः निरूपिताः। तेषु दशवर्गेषु पञ्चमांशसाधनं नितान्तभिन्नरीत्या ताजिकग्रन्थे विहितं। यथा जातकग्रन्थेषु त्रिंशांशस्य परिकल्पना वर्तते तथा अत्र ताजिके न दृश्यते। जातकशास्त्रेषु ग्रहाणां मित्र समशत्रुता च नैसर्गिकरूपेण निर्धारिता भवति, परन्तु ताजिकशास्त्रे स्थानभेदेन ग्रहाणां सम्बन्धे अपि परिवर्तनं भवति। प्रत्येकं ग्रहात् तृतीय, पञ्चम, नवम, एकादश स्थानेषु स्थिताः ग्रहाः मित्राणि भवन्ति तस्य ग्रहस्य। तथा च ग्रहस्थानात् द्वितीय, षष्ठ, अष्टम, द्वादश स्थानेषु स्थितग्रहाः तस्य समाः भवन्ति। एवमेव ग्रहस्थानात् प्रथम, चतुर्थ, सप्तम, दशम स्थानेषु स्थिताः ग्रहाः तस्य शत्रवः भवन्ति। ताजिकशास्त्रेषु पञ्चवर्गीयबलसाधनस्य विशिष्टप्रक्रिया विहिता। तदर्थं 12 राशिषु ग्रहाणां विशेषसीमा निर्धारिता। तस्याः सीमायाः यवनभाषायां हद्दा इति संज्ञा विहिता। अस्य प्रयोगः जातकग्रन्थेषु न प्राप्यते। ग्रहाणां पञ्चप्रकारैः बलनिर्धारणं तत्र विहितं। गृहबलम्, उच्चबलं, हद्दाबलं, दृष्काणबलं, नवांशबलं चेति। तत्र एकेनैव श्लोकेन ग्रहाणां 7, 8, 6, 9, 11, 12 साधनं निरूपितं। सः च श्लोकः अस्ति लविकृतो व्योमचरो अङ्गशैलवस्वङ्क दिग्रुद्रगुणः खरामै भक्तो गतास्तर्कनगाष्टनन्द दिग्रुद्रभागा कुयुतः क्रियात्स्युः। 12 वर्गवशादपि बलनिर्धारणं ग्रन्थे विहितं। ताजिकशास्त्रे फलकथनार्थं वर्षेश्वरस्य अत्यधिकं महत्त्वं विहितं। तदर्थं प्रतिवर्षं पञ्चाधिकारिणां मध्ये वर्षेश्वरस्य निर्णयः क्रियते। तेषु प्रथमः जन्मलग्नपति, द्वितीयः वर्षलग्नाधिपति, तृतीयः मुन्थाराश्याधिपति, चतुर्थः त्रिराशिपतिः, पंचमः दिवाजन्मनि सूर्यराश्याधिपतिः, रात्रिजन्मनि चन्द्रराश्याधिपतिः। एते 5 अधिकारिणः भवन्ति। ताजिकशास्त्रे मुन्थः ग्रहस्य विशिष्टपरिकल्पना वर्तते। जन्मकाले जन्मलग्नस्पष्टतुल्ये एव मुन्थः भवति। तदनन्तरं प्रतिवर्षम् एकैकराशेः सा भोगः करोति। अतः प्रतिमासं सार्धम् अंशद्वयं प्रतिदिनं पञ्चकलातुल्यं मुन्थहायाः गतिः भवति। यथोक्तं स्वजन्मलग्नात् प्रतिवर्षमेकैकराशिभोगान् मुन्थहावनुभ्रमोत। ग्रहाणां दृष्टयः ताजिकग्रन्थे जातकशास्त्रात् भिन्नाः भवन्ति। ग्रहस्थानात् नवम-पंचमस्थानयोः प्रत्यक्षस्नेहदा दृष्टिः भवति। तृतीय-एकादशस्थानयोः गुप्तस्नेहकरी दृष्टिः भवति। ग्रहस्थानात् चतुर्थ-दशमस्थानयोः गुप्तशत्रुदृष्टिः भवति। तथा च प्रथम-सप्तमस्थानयोः प्रत्यक्ष वैरकरा दृष्टिः भवति। दृष्ट्यानुसारेणेव ग्रहाणां शत्रु-मित्र-समादिग्रहाणां निर्धारणं क्रियते। यदि ग्रहाः शत्रुदृष्ट्या परस्परं पश्यन्ति तदा ते परस्परं शत्रवः भवन्ति। दृष्टिं यदि न भवति तदानीं ते परस्परं समाः भवन्ति। तदनन्तरं 16 योगाः विहिताः। वर्षफलसाधनार्थं 16 योगानां सर्वाधिकमहत्त्वं विहितं। तेषु इत्थशालादियोगास्तु प्रश्नशास्त्रे सर्वैः अपि परवर्ती आचार्यैः स्वग्रन्थेषु प्रोक्ताः।
तेषां सर्वेषां षोडशयोगानां नामानि यवनभाषायाम् एव विहितानि सन्ति। यथोक्तं प्रागिक्कवालोपर इन्दुवारस्तथेत्तशालोपर ईसराप नक्तं ततस्याद्यमयामणाओ कब्बूलतो गैरिकब्बूलमुक्तं खल्लासरं रद्दमथोदुफाली कुत्थं चतुर्थो तदीवीरनामातं वीरकुत्थो दुर्फश्च योगासु षोडशे सा कथयामि लक्ष्म। प्रश्नशास्त्रेषु षोडशयोगेषु इत्थसालयोगस्य सर्वाधिकतया प्रयोगः दृश्यते। यदि अल्पगतिकग्रहः अग्रे भवति, शीघ्रगतिकग्रहः पृष्ठे भवति, तदानीं किञ्चित् कालानन्तरं शीघ्रगतिकग्रहः मन्दग्रहस्य समीपे गत्वा स्वकीयं तेजं मन्दगतिकग्रहं ददाति। अनेनैव इत्थसालयोगो सम्पद्यते। अस्य इत्थसालयोगस्य अपरनाम मुथुशीलयोगोऽपि वर्तते। इत्थसालयोगेन त्रिकालेष्वपि फलविचारः क्रियते। अनेन अस्य त्रयः भेदाः विहिताः: भूत इत्थसालः, वर्तमान इत्थसालः, भविष्यत् इत्थसालं च। कब्बुलादियोगानामपि निर्माणम् इत्थसालयोगस्य साहाय्येनैव भवति। षोडशयोगानन्तरं 4 हर्षस्थानानि ग्रन्थे विहितानि। तदनन्तरं सहमविचारः विहितः। वर्षफलकथनार्थं वर्षलग्नस्पष्ट ग्रहस्पष्टवशाच्च 50 सहमानां साधनं क्रियते। राहुकेतवोः तत्र आवश्यकता न भवति। यथा षोडशयोगानां नामानि यवनभाषायाम् आसन् तथा सहमानां नामानि न सन्ति। सहमानां नामानि तु संस्कृतभाषया एव निबद्धानि। यथा उक्तं पुण्यं गुरुर्ज्ञानयशोथमित्रं माहात्म्यमाशा च समर्थता च भ्राता ततो गौरवराजतात माता सुतो जीवितमम्बुकर्म इत्यादयः। तदनन्तरं पात्यायनी दशा विहिता। यथा जातकशास्त्रे सम्पूर्णजीवनस्य फलादेशकथनार्थं जन्मतः मृत्युपर्यन्तं सूर्यादिग्रहाणां दशा अन्तर्दशाद्वारा विचारः क्रियते, तथैव ताजिकशास्त्रे सम्पूर्णवर्षस्य फलप्रतिपादनार्थं सर्वेषां ग्रहाणां पात्यायनी दशा अन्तर्दशायाः प्रयोगः क्रियते। अस्यां दशायां लग्नसहितसप्तग्रहाणां दशा अन्तर्दशा भवति। राहुकेतवोः अत्रापि प्रयोगः न भवति। तदनन्तरं मासप्रवेशस्य दिनप्रवेशकालस्य विवेचनं कृतमस्ति। मासप्रवेशस्य दिनप्रवेशस्यापि कुण्डलीवशात् फलकथनं ग्रन्थे विहितं। संज्ञातन्त्रे एतावन्तः एव विषयाः निरूपिताः। इदानीं द्वितीयं वर्षतन्त्रम्। वर्षतन्त्रे मुख्यरूपेण वर्षफलस्य विवेचनं वर्तते। तत्रादौ वर्षतन्त्रे वर्षेश्वरनिर्णयः विहितः। सूर्यादिग्रहाः यदि वर्षेश्वराः भवन्ति तदानीं किं फलं भविष्यति इति विहितं। यदि वर्षेश्वरः सबलः भवेत्, निर्बलः भवेत्, मध्यमबलश्च भवेत् तदा पृथक् पृथक् फलानि विहितानि। हद्दाफलं, मुन्थःफलं, राहोर्मुखपुच्छलक्षणानि, वर्षस्य अरिष्टविचारः, अरिष्टभङ्गविचारः इत्येता विषयाः वर्षतन्त्रे निरूपिताः। तदनन्तरं प्रथमभावादारभ्य क्रमेण सर्वेषां भावानां फलानि सविस्तरेण विहितानि वर्षतन्त्रे। लग्नेशादीनां फलवर्णनार्थे इत्थशालादियोगानामपि प्रयोगः भवति। यथा उक्तं जन्मषष्ठाधिपे भौमे वर्षे षष्ठगते रुजा क्रूरेत्थशाले विपुलः सुदृग्योगतस्तनोः। यदि जन्मलग्ने मङ्गलः षष्ठे सह भवेत् तथा च वर्षकुण्डल्यामपि भौमः षष्ठभावस्थो स्यात् तदा सः रोगकारकः भविष्यति। यदि च भौमः तस्मिन् वर्षे केनचित् पापग्रहेण इत्थशालयोगः करोति तदा तु तस्मिन् वर्षे महान् कष्टकारकः रोगः भवति। परन्तु यदि भौमस्योपरि शुभग्रहाणां दृष्टिः भवति तदा स्वल्परोगः एव भवति। प्रत्येकं भावस्य दशाधिकश्लोकैः फलानि विहितानि सन्ति। तान् ज्ञात्वा निश्चयेन वर्षस्य सूक्ष्मफलकथनं कर्तुं शक्यते। भावफलवर्णनसन्दर्भे स्थानान्तर्गतानां ग्रहाणां फलं, दुष्टस्थानस्य वर्षेशस्य फलं, वर्षे सामान्यतः शुभाशुभफलम् इत्यादि विषयाः अपि विहिताः सन्ति। 12 भावानां फलवर्णनानन्तरं दशाक्रमविचारः प्रस्तुतः ग्रन्थे। सूर्यादिग्रहाणां दशायाम् अन्येषां ग्रहाणाम् अन्तर्दशायाः फलानि अपि विस्तरेण विहितानि। तदनन्तरं सकलभावस्थग्रहफलानि विहितानि। यथा धनभावस्थ सर्वे ग्रहाणां फलं, नवमभावे सर्वेषां ग्रहाणां फलम् इत्यादयः। भावानां फलवर्णनानन्तरं मासप्रवेशफलानि, मासलग्नसम्बन्धि शुभाशुभफलानि, दिनस्वामीनिर्णयं, दिनेशफलं, दिने ग्रहाणां शुभाशुभफलं, नवांशेषफलं, स्वप्नसम्बन्धिफलानि च वर्षतन्त्रे विहितानि सन्ति। इत्येवं प्रकारेण वर्षतन्त्रस्य विषयाः समाप्यन्ते। तृतीयं प्रश्नतन्त्रम्। अल्पकालस्य फलस्य बोधः एव ताजिकशास्त्रस्य प्रमुखविषयः। प्रश्नशास्त्रमपि तात्कालिकमेव प्रश्नस्य उत्तरं तदानीमेव निर्दिशति।
अतः ताजिकशास्त्रे प्रश्नतन्त्रस्यापि समायोजनं कृतम्। ताजिकोक्तानाम् इत्थशालादियोगानां प्रयोगमपि विशेषेण प्रश्नशास्त्रे एव भवति। ताजिकनीलकण्ठीग्रन्थे दैवज्ञनीलकण्ठेन प्रश्नतन्त्रे विविधप्रश्नग्रन्थानाम् उद्धरणानि अपि प्रदत्तानि। न केवलं यवनैः प्राप्ताः विषयाः तत्र वर्णिताः, अपि तु भारतीय आचार्यैः ये विषयाः प्रश्नविषये वर्णिताः तेषामपि सर्वेषां समाहारः ताजिकनीलकण्ठीग्रन्थे तेन कृतम्। ते च ग्रन्थाः सन्ति प्रश्नचण्डेश्वरः, भुवनदीपकं, समरसिंहकृति, षट्पञ्चाशिका, प्रश्नदीपकम् इत्यादि ग्रन्थानाम् उद्धरणानि तत्र प्रदत्तानि। एतैः ग्रन्थैः सह स्वकीयमौलिकश्लोकाः अपि तेन तत्र विहिताः। लग्नादारभ्य सर्वेषां द्वादशभावानां विषयाणां प्रश्नाः अस्मिन् भागे अर्थात् प्रश्नतन्त्रे विवेचिताः सन्ति। द्वादशभावसम्बन्धिप्रश्नवर्णनोपरान्तं विशेषप्रश्नविचारः विहितः। यथा दूरस्थजनः जीवति अथवा मृतः अस्ति, परचक्रस्य आगमः कदा भविष्यति, दुर्गप्रश्नः, रोगिणः शुभाशुभप्रश्नः, देवदोषज्ञानं, सन्ततिप्रतिबन्धकदोषनिरूपणं, नष्टद्रव्यवस्तुलाभः, चौरप्रश्नः, भोजनप्रश्नः, स्वप्नविचारः, कलहप्रश्नः, बद्धमोक्षप्रश्नः, नौकाप्रश्नः, क्रयविक्रयप्रश्नः, सस्यनिष्पत्ति इत्यादि प्रश्नाः अस्मिन् तन्त्रे निरूपिताः। प्रश्नस्य प्रकीर्णाध्यायेऽपि प्रश्नसम्बन्धिता एव विविधविषयाः निरूपिताः सन्ति। यथा कार्यसिद्धिविचारः, लाभालाभविचारः, सूरतप्रश्नः, महर्गचिन्ता इत्यादयः। ताजिकनीलकण्ठीग्रन्थस्य अन्ते टीकाकारेण परिशिष्टरूपेण मुन्तहाजनित अशुभफलानां शान्त्यर्थम् उपायाः विहिताः सन्ति। तेषु दानविधयः, अनुष्ठानादि च निरूपिताः सन्ति। 12 शतवर्षाणि यावत् भारते यवनानाम् आधिपत्यमासीत्। भारतीयज्योतिषशास्त्रस्य बहवो गणितग्रन्थाः, ज्योतिषग्रन्थाः च तस्मिन् काले अरबिक् पारसिक् भाषायाम् अनुवादिताः। यथा भास्कराचार्यस्य लीलावतीग्रन्थस्य पारसिक् भाषायाम् अनुवादः अक्बरस्य आज्ञया फैजीसंज्ञकविदुषा 87-15 ईस्वीकाले कृतः। तथैव शाहजहाँ राज्ञः शासनकाले उल्लासरसीदा संज्ञकविदुषा बीजगणितस्य अरबीभाषायाम् अनुवादः कृतः। तथैव ये विषयाः यवनानां ज्योतिषशास्त्रे उपयोगिनः आसन् तेषां भारतीयाचार्यैः संस्कृतभाषायाम् अनुवादः कृतः। यथा अरबीभाषायाः मिजास्तीनसंज्ञकः सिद्धान्तज्योतिषग्रन्थः राजा जयसिंहकाले जगन्नाथेन संस्कृतभाषायाम् अनुवादितः। तस्य ग्रन्थस्य सिद्धान्तसम्राटसंज्ञा। तथैव अरबीभाषायाः युक्लेदग्रन्थस्य अनुवादः रेखागणितं नाम्ना पण्डितजगन्नाथेन कृतः। न केवलं गणितग्रन्थाः अपि तु फलितज्योतिषविषयेपि ये विषयाः उपयोगिनः आसन् तेषामपि संस्कृतभाषायाम् अनुवादः अभवत्। जातकशास्त्रे कदाचित् दैवज्ञैः अनुभूतं यत् ग्रहाणां दशान्तर्दशामात्रेण वर्षफलप्रतिपादने दिनफलप्रतिपादने किञ्चित् स्थूलत्वम् आयाति। परन्तु तैः दृष्टं यत् यवनानां ताजिकपद्धतिः वर्षकुण्डल्याधारेण पात्यायनी दशाद्वारा इक्कवालादि षोडशयोगैः 50 सहमानां माध्यमेन मासकुण्डली दिनकुण्डल्याधारेण च सूक्ष्मफलानि कर्तुं पारयन्ति। अतः भारतीयाचार्यैः ताजिकपद्धतिरपि फलकथनार्थे स्वीकृता। तथा च ताजिकशास्त्राणां विविधग्रन्थानां संस्कृतभाषायाम् अनुवादः कृतः। अस्य शास्त्रस्य उपयोगितां दृष्ट्वा दैवज्ञैः सहर्षं शास्त्रमेतत् स्वीकृतम्। अस्य शास्त्रस्य परिचयः, अस्य शास्त्रस्य प्रमुखग्रन्थाः, ग्रन्थकाराः, प्रमुखविषयाश्च अस्मिन् पाठे संक्षेपेण विहिताः। आशा अस्ति यत् भवतः अवश्यमेव ज्ञानवर्धनं ताजिकशास्त्रविषये अभवत्। धन्यवादः।